धियं सूरे वारिमृदां यथा विनिमयो यत्तत्सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः कोर्जितकैतवोत्तरमो निर्मत्सराणां सुतां वेद्यं वास्तवमत्र वस्तुहितं तापत्र्योन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते हृदिभिः शुश्रूषभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रथमालयं मुहुरहो रसिका भुविभावुकाः हरये नमः। हरे नमः। व्यवस्थाय च पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां दध्यो मुकुन्दाङ्घ्रिम् अनन्यभावः मुनिव्रतः मुक्तसमस्तसङ्गः। इदानीं पुनः उच्यते सः किम् अकरोत्, राजा किम् अकरोत्? एकनिमेषम्। ನಾಳೆಯಿಂದ ನಾಳೆ ಬೇಡ, ಬಿಸಿ ಇದೀವಿ ಸ್ವಲ್ಪ. ಹೌದು, ನಾಳೆಯಿಂದ ನಾಡಿದ್ದಾಗ್ಬೋದು. ಹಾಂ, ಓಕೆ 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 ಓಕೆ. इति व्यवस्थापित पाण्डवेयः इत्येवं रूपेण विष्णुपद्यां, विष्णुपदी नाम गंगा, विष्णुपद्यां गंगायां सः प्रायोपवेशं प्रति व्यवस्थाय प्रायोपवेशः करणीयः इति सर्वान् प्रति उक्त्वा तत्र व्यवस्थाय अर्थात् निश्चित्य गंगा माहात्म्य निश्चयपूर्वकं प्रायोपवेशं कृत्वा गंगायाः यन्महत्त्वं वर्तते तद्महत्त्वं ज्ञात्वा तत्रैव यदि भागवतस्य ऋषीणां भागवतस्य इति इदानीं न ज्ञातं, तस्य उत्तरत्र मुनीनाम् उपदेशः मया गंगानद्याम् एव स्वीकरणीयः इति निश्चित्य गंगा माहात्म्य निश्चयपूर्वकं प्रायोपवेशं कृत्वा मुकुन्दाङ्घ्रिं दध्यौ, मुकुन्दस्य अंघ्रिम् अर्थात् भगवतः चरणारविन्दं दध्यौ ध्यातवान् इत्यर्थः। ध्यानमकरोत्, मुकुन्दाग्रिं दध्यौ। कथम्? अनन्यभावः सः पाण्डवेयः इति अर्थः। कः कः दद्यौ, कः दद्यौ, कः ध्यानं कृतवान् इति चेत् पाण्डवेयः। पाण्डवेयः इति तत्कुल औचित्यं दर्शयति अत्र। यतः पाण्डवेयः इति अत्र कुतः उच्यते? परीक्षित् इति नोक्तम्। कुतः? पाण्डवानाम् अयं स्वभावो वर्तते, धर्मे ते निष्ठाः, अत एव तत्कुलप्रसूतः अयं परीक्षित्। अतः अयमपि धर्मनिष्ठो भूत्वा गङ्गानद्याम् एव उपदेशं स्वीकर्तुं मनश्चकार इत्यर्थः। अतः अत्र परीक्षित् इति शब्दप्रयोगं विना पाण्डवेयः इति शब्दप्रयोगः कृतः। अर्थात् अयमपि पाण्डवाः इव अयमपि धर्मनिष्ठः इति सूचयितुं पाण्डवेयः इति शब्दप्रयोगः कृतः। अनन्तरम् अनन्यभावः न विद्यते, अन्यस्मिन् विषये भावः मनः यस्य सः अनन्यभावः। अन्यस्मिन् विषये तस्य इदानीं मनः नास्ति। राज्यं किं भवति, तस्य सम्पत् कुत्र गच्छति, कः राजा भवेत् इत्यादिकं सर्वम् अविचार्य सः केवलं भगवती मनःप्रणिधानं विधाय सः अनन्यभावः मुनिव्रतः शमदमादियुक्तः
मुनीनां व्रतं किं शमदमादिसाधनसम्पत् अतः शमदमादियुक्तः अतः एव मुक्तः मुक्तः समस्तसङ्गः इति वर्तते परित्यक्तः इत्यर्थः कुत्र परित्यक्तः परित्यागं कुत्र कृतवान् समस्तसङ्गेषु देहयोगेहादिषु समस्तेषु च सङ्गः देहगेहादिषु सर्वत्रापि स्नेहं सः परित्यज्य मुक्तसमस्तसङ्गः कथं विग्रहवाक्यं समस्तानि च सङ्गानि समस्तसङ्गानि मुक्तानि समस्तसङ्गानि येन सः मुक्तसमस्तसङ्गः अथवा समस्तेषु देहादिषु मुक्तः समस्तेषु समस्तेषु सङ्गः समस्तसङ्गः मुक्तः समस्तसङ्गः येन सह मुक्तसमस्तसङ्गः इति विग्रहवाक्यम् अर्थात् स्वकीयदेहे गेहादिषु राज्यादिषु सम्पदादिषु च इदानीं सम्बन्धं परित्यज्य केवलं भगवति मनः धृत्वा तत्र विधाय सः दध्यौ इति अर्थः इति व्यवस्थाय च पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां दद्यो मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः त्रिविक्रमः त्रिविक्रमा वदतु आम् इदानीम् आकाङ्क्षां वदतु दद्यो कः दद्यो अ, पाण्डवे दद्यो पाण्डवेः दधौ दद्यो अस्माकं ग्रन्थे दधौ तदौ भवतु अपि समीचीनं भवति हम्म, हम्म, पाण्डवेः दधौ हम्म। किं कीदृशाः किं पाण्डव किं ददौ किं दधौ किं हम्म। मुकुन्दाङ्घ्रिं मुकुन्दाङ्घ्रिं दद् दधौ मुकुन्दाङ्घ्रिं दधौ ददौ इति समीचीनं न भवति भोः आम् किं ददौ नाम धृतवान् इत्यर्थः दध्यौ नाम ध्यातवान् इत्यर्थः ध्यातवान् ध्या धातोः ध्यै एवं ध्यै चिन्तायां अत्र धा दुधान् एवम् एवं तद् न भवेत् तत् न समीचीनं मुकुन्दाङ्घ्रिं आ, मुकुन्दाङ्घ्रिं दध्यौ दध्यौ आम् आम् पाण्डवेयः आम् मुकुन्दाङ्घ्रिं दद्यौ अनन्तरं मुकुन्द वद कीदृशः पाण्डवेयः अनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः वेरि गुड् समीचीनम् एकमेव वाक्येन उक्तम् एवञ्च ताश पाण्डवेयः मुकुन्दाङ्घ्रिं दद्यौ अनन्तरं किं कृत्वा अ, अ, संस्थाय व्यवच्छिद्य व्यवच्छिद्य विवच्छिद्य इति वर्तते वा आमां ग्रन्थे अस्माकं व्यवच्छिद्य व्यवस्थाय इति नास्ति वा किम् अत्र इति व्यवस्थाय इति वर्तते व्यवस्था व्यवच्छिद्य व्यवस्थित अपि समीचीनम् इति वा समीचीनम् अर्थं अनन्तरं गच्छति व्यवच्छिद्य Mhm. अनन्तरं किं किं प्रयो किं व्यवच्छिद्य किं प्रायोपवेश प्रयोपवेशं इदं व्रतं प्रयोपवेशं व्रतं कुत्र व्यवच्छिद्य इत्यस्य अर्थः कः किं व्यवच्छिद्य इत्यस्य अर्थः कः छित् तत्र ल्याप् पितृद्वैतीकरणे इति धातुः वर्तते छित् छिद्य छेदनं कृत्वा छेदनम् अवच्छिद्य व्यवच्छिद्य अहं मन्ये यत् अन्याम् असारं सः त्यक्तवान् इत्युक्ते नैव भोः एतत् तात्पर्यमुच्यते अत्र शब्दस्य अन्वयः भवेत् किं व्यवच्छिद्य प्रायोपवेशं व्यवच्छिद्य किं प्रायोपवेशं त्यक्तवान् वा ओके अस्तु ज्ञातं वा ज्ञातं तत्र ज्ञातं अन्यत् पुराणम् इत्यादिकं न वक्तव्यं कथां न वक्तव्यम्
तद् अन्यत्र वर्तते तत्र किं वर्तते मुक्तसमस्तसङ्गः इति वर्तते तत्र आम् अत्र इदानीं व्यवच्छिद्य अतः एव आकाङ्क्षा क्रियते Mhm. व्यवच्छिद्य किं व्यवच्छिद्य प्रायोपवेशं व्यवच्छिद्य Mhm. किं प्रायोपवेशं त्यक्तवान् इत्यर्थो वा व्यवच्छिद्य इत्यस्य सङ्कल्पम् इत्युक्ते सङ्कल्पं कृतवान् सङ्कल्पं कृतवान् व्यवच्छिद्य इत्यस्य अर्थः कः व्यवच्छेदः व्यवच्छेदः इति वर्तते व्यवच्- व्यवच्छेदः व्यवच्छेदः आ- अवच्छेदः अवच्छेदः अर्थः सम्यक् मया न ज्ञायते अतः उच्यते अनेकाः अर्थः भवितुं शक्नोति व्यवच्छेदं नानं व्यवच्छेदः अवच्छेदः इदानीं शब्दकोशं पश्यामि अतः नैव वि अवच्छिद्य छिद्य इत्यस्य किं छिद्रद्वैधीकरणे इति धातुः आमाम् छेदनं कृत्वा इत्यर्थः व्यवच्छेदः नाम प्रतिबन्धकः इत्यर्थः आचार्य तत्र वदति किं शब्दकोशः डिवैडिङ्ग् सेपरेटिङ्ग् कटिङ्ग् आफ् छेदनम् आम् छेदनं प्रायः छेदन अर्थः एवम् अप्ते शब्दकोशः इदानीं तत् न उपयुज्यते अत्र आम् न उपयुज्य उपवेशं व्यवच्छिद्य इत्यस्य अर्थः एवं व्यवच्छेदः तर्हि इत्यस्य प्रतिबन्धकः इत्यपि अर्थो वर्तते हम्म, परन्तु प्रायोपवेशं प्रतिबद्ध्य इति अर्थः भवति हम्म, तन्मास्तु अतः तन्मस् प्रायो इति व्यवस्थाय इति व्यवस्थाय हम्म, व्यवस्था अस्तु व्यवस्थाय इत्यस्य निश्चित्य इत्यर्थः आम् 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 समीचीनम् अतः अतः मरिष्यमाणः अयं तीर्थ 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 तीर्थोत्तमत्वात् विष्णुपद्यां गङ्गायाम् अनशव्रतं करिष्ये इति प्रायोपवेशं प्रति व्यवस्थाय निश्चित्य सः अनन्यभावः अनन्यचेताः अर्थात् राज्यभारादिषु अंतराहि राज्यभारादिचिन्ता रहितः सन् विष्णौ एकमनाः मुनीनां निवृत्तानां ज्ञानिनां व्रतमेव व्रतं यस्य सः मुनिव्रतः अर्थात् वाचालत्वरहितः वा मुनि व्रतं मुनिव्रतः इत्यस्य अर्थः कः मुनयः किं कुर्वन्ति मुनिः इत्यस्य अर्थः कः मौनयुक्तः मुनिः भवति एवञ्च एवं वाग्व्यवहारं न कुर्वन्ति केवलं ध्यानमग्नाः भवन्ति तदेव वाचालत्वरहितो वा अत एव मुक्ताः समस्ताः संगाः पुत्रादि विषयस्नेहाः यस्य सः मुक्तसमस्तसङ्गः सः एवं तदुक्तम् अत्र मुक्तसमस्तसङ्गः समस्तेषु सङ्गः समस्तसङ्गः मुक्तः समस्तसङ्गः येन सह मुक्तसमस्तसङ्गः अथवा एवं वाक्यं कर्तुं शक्यते मुक्तसमस्तसङ्गः इत्यस्य मुक्ते मुक्तः कः हरिः मुक्ते हरौ समस्तसङ्गः इत्यस्य समस्तानां श्रोत्रादि इन्द्रियाणां सङ्गः मुक्ते समस्तसङ्गः इत्यस्य इन्द्रियैः अन्यप्रसङ्गम् अन्तरेण तत्कथाश्रवणादिप्रसङ्गः यस्य सः इति तथा अर्थः भवति मुक्ते समस्तसङ्गः अर्थात् मुक्ते हरौ एव तस्य सर्वेषाम् इन्द्रियाणां समस्तानाम् इन्द्रियाणां सङ्गः यस्य सः मुक्तसमस्तसङ्गः सः पाण्डवेयः परीक्षितविष्णुपद्यां प्रायोपवेशं प्रति स्थितः मुकुन्दाङ्घ्रिमेव दध्यौ केवलं मुकुन्दस्य अङ्घ्रिमेव ध्यातवान् इत्यर्थः चः समुच्चये अवधारणे च
इति आचार्य, हाँ, तर्हि भवतां पुस्तकम् एतत् कीदृशः पाठः? तदेव व्यवस्था। दक्षिणः हाँ? दक्षिणः पाठः एवं अथ व्यवस्थाया इत्येव वर्तते। न न न इत्युक्ते भिन्नः पाठः वर्तते तत्र ग्रन्थेषु। भवतां कीदृशः पाठः? दाक्षिणात्यपाठः। दाक्षिणात्यपाठः। समीचीनं वर्तते। हम्म, अत्र व्याख्यानं वर्तते, तद् आवश्यकं भोः। यतः पाठस्य पूर्णरूपेण यस्य व्याख्यानम् उपलभ्यते तद्व्याख्यानं स्वीकर्तुं शक्यते। सः पाठः स्वीकरणीयः। इदानीं विजयध्वजतीर्थैः एवं यदुपत्याचार्यैः अत्र पूर्णरूपेण ग्रन्थस्य व्याख्यानं कृतमस्ति। अतः तैः व्याख्यानप्रसङ्गे तैः पाठः परिशोधितः भवेत्। यतः अर्थः उपवर्णनीयः किल। अर्थोपवर्णनप्रसङ्गे यदि पाठः समीचीनः न भवति तर्हि अर्थं कथं वा समीचीनं वक्तुं प्रभवन्ति ते न प्रभवन्ति किल। अतः इदानीम् इति व्यवस्था यद पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यं दध्यौ मुकुन्दाङ्घ्रिम् अनन्यभावः मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुः भुवनं पुनानाः महानुभावाः मुनयः सशिष्याः प्रायेण तीर्थाधिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः। समीचीनं वर्तते। तत्र तत्र उपजग्मुः इत्यर्थः। तस्मिन् प्रदेशं प्रति यत्र सः प्रायोपवेशं स्वीकृतवान् तत्र उपजग्मुः आगताः। जगाम जग्मतुः जग्मुः गमनृगतौ धातुः लिट्लकारः जग्मुः इति रूपम्। तत्र भुवनं जग्मुः। किं प्रति जग्मुः? भुवनं प्रति। तत्र नैव तत्र जग्मुः। के जग्मुः? मुनयः जग्मुः। कीदृशाः मुनयः? सशिष्याः। कीदृशाः? महानुभावाः। पुनः कीदृशाः? भुवनं पुनानाः। हरि ओम्। आमाम् हरि ओम्। शृणोति? आमाचार्य। परन्तु चित्रं न पश्यामः। भवतु। अतः उपजग्मुः इति प्रायेण तीर्थाधिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः महानुभावाः मुनयः सन्तः इति तत्र अन्वयः। तत्र तं देशं तद्देशस्थं तम् उपजग्मुः इत्यर्थः। तम् इति वर्तते, तद्देशस्थं तम् उपजग्मुः इति उक्तम्। कुतः तत्र समागताः? पवित्रीकर्तुम् इति वर्तते। तत्र पवित्रीकर्तुं ते अत्र समागताः। ननु यात्रायाः तेषां कर्तव्यतया इदानीं मुनयः तीर्थयात्रां कुर्वन्ति। एवञ्च तीर्थयात्रां प्रति तैः गन्तव्यमासीत्। अतः अस्याः गङ्गायाः अपि तीर्थत्वात् तदर्थमेव ते अत्र आगताः इति गम्यः स्यात्। अतः गङ्गा परिसरः तीर्थक्षेत्रं किल। अतः तदर्थम् आगताः इति वक्तव्यमासीत्। तद्विहाय पुनः अत्र तीर्थादिगमापदेशैः आगताः इति कुतः उच्यते इति चेत् तदेव उच्यते प्रायेण तीर्थयात्राव्याजैः तेषां तीर्थाभिगमनमपि परार्थमेव। तीर्थं प्रति तीर्थप्रदेशं प्रति गमनमपि कुतः? परार्थमेव। अतः तदेव उच्यते तीर्थाधिगम अपदेशैः
तीर्थक्षेत्रं प्रति गमनव्याजेन तत् सर्वानपि पवित्रीकर्तुं स्थलं पवित्रीकर्तुं स्वयं हि तीर्थानि पुनन्ति सन्तः स्वयं सन्तः तीर्थानि पुनन्ति स्वयमेव ते यत्र गच्छन्ति तत्र तत्क्षेत्रं तीर्थं भवति एवञ्च तीर्थीकुर्वन्ति तीर्थानि इति उक्तम् अतः स्वयं हि तीर्थानि पुनन्ति सन्तः प्रायेण तीर्थादिगम उपदेशैः तत्र उपजग्मुः इत्यर्थः तत्रोपजग्मुर्भुवनं पुनान महानुभावा मुनयः सचित्याः प्रायेण तीर्थादिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः इति वर्तते अत्यन्तं समीचीनं वर्तते आचार्य, हा। क्षम्यतां, पूर्वश्लोकविषये इतोपि कश्चित् सन्देहः वर्तते। मया इदानीं तत्र उद्घटितां टीकाः, सिद्धारटीका, विश्वनाथचक्रवर्तिनटीका, तत्र सर्वत्र व्यवच्छिद्य एव लिखितं, टीकायामेव, टीकायां व्यवच्छिद्य, सिद्धारः अपि व्यवच्छिद्य लिखितवान्। तत् कथं भवति, कथं तत्र तत्र अर्थः किम् उपवर्णितः Ништитя. निश्चित्य, व्यवच्छिद्य Велосипедия ништитя. सः अर्थः आनीतः कथञ्चित् इति मन्ये। Вишванатха то же самое. Зато Датхьял написано. У Дживы Госвами. Мгм. А где вы тут видите Дживы с вами? Крамасандарбха? Да, Рама или что? Сандарбха. Ага. Подождите, а где тут? А, Дадьяо, да-да-да, Дадьяо, да, точно. Вот. Очень ништятя, повешен пройти. Лакши критя. Ну да, вот лакши критя. Повешен пройти лакши критя. Ну, то есть это, видимо, приставки, они так сильно изменяют смысл. Ну, вероятно, что да, есть такая возможность. Видите, а по словарю это только cut-off. Мгм. Как-то это надо. Может, это из-за Ви, которая все перевернула. Ви это может быть тоже несколько вариаций иметь ви. Вишешена, может быть ви противоположность, вигата, может быть там несколько тоже вариаций. Но я так понимаю, что надо на комментарий именно все-таки ориентироваться, значение, которое дает. Вот, хотя вот у них, видите, интересно, почему-то так. Ну да. Химачарья सर्वे Шидхарасья Тикам मां Анитаван. दर्शयति वा भवतां सकाशे वर्तते सिद्धार न वर्तते सर्वमपि न अयं श्लोकः श्लोकः Seven. नवदश अध्यायः अष्टमः श्लोकः Саптама. 19 वा 18 अध्यायः 19 19. 19 मध्ये 19 मध्ये 8 श्लोकः 7. ओहो सप्तमः श्लोकः सप्तमः श्लोकः मत्समीपे वर्तते सर्वं Ну, learn санскрит это у нас слабенькая аргументация, Александр Прабоджи. Не советую туда, там только по разговорному можно сориентироваться.
это несерьезный словарь, на самом деле. Апте, Вильямс, вот это вот все, в принципе. А давайте посмотрим этот, какой-нибудь этот... Шабдакал Падрума, что говорит? इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं पद्यां दद्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गहो इति Мгм. अत्र श्रीधरीयव्याख्यानमध्ये व्यवच्छिद्य सर्वत्रापि अत्र मूले व्यवच्छिद्य इति लिखितम् अत्र Ам, ам. या गंगा लसन्ति श्रीः Munir Williams in this dictionary. Yeah, Alexandra already sent it. Resolve one. Cutting. This is the last one meaning, but anyway, it is here. एवम् अर्थस्तु अर्थः सर्वैः एक एव अर्थः लिखितः निश्चित्य इति परन्तु व्यवच्छिद्य इत्यस्य निश्चित्य इति अर्थः कथम् आगच्छति इति तावदेव एवम् अत्रापि श्रीधरीये तथा उक्तं वंशधरीव्याख्यानेपि वंशधरी इति वर्तते अतः सोऽपि एवं करोति व्यवच्छिद्य निश्चित्य इत्येव लिखितम् अत्र एवं वीरराघवव्याख्यानं वर्तते वीरराघवव्याख्यानेपि सः पाण्डवेयः विष्णुपद्यां गङ्गायां प्राववेशं व्यवच्छिद्य विनिश्चित्य इति लिखितं तैः अपि अनन्तरं विजयध्वजतीर्थैः पुनः तत्रैव व्याख्यानम् उपलभ्यते दशव्याख्यानेषु मध्ये तत्र पुनः विष्णोः मुनीनां निवृत्तानं तत्र प्रायोपवेशं प्रति व्यवस्थाय निश्चित्य इत्येव अर्थः लिखितः परन्तु जीवगोस्वामी किं लिखति जीवगोस्वामी लिखति तत्र नास्ति तत्र लघु तत्र किञ्चित् केवलं कीदृशः सन्दद्यौ तत्राह मुक्ता अनन्येति च केवलम् एवं किमपि न लिखितम् कीदृशः सन् दद्यौ तत्र अहं मुक्त इति अनन्येति परन्तु अत्र जीवगोस्वामी स्वीक्रियते दध्यौ इति वर्तते एवम् एवं तत् अस्माभिः परिलक्षितमपि दध्यौ ददौ इति न दध्यौ इत्येव वर्तते विश्वनाथचक्रवर्ती किं लिखति व्यवच्छिद्य निश्चित्य इत्येव लिखति प्रायोपवेशं प्रति लक्ष्यीकृत्य इत्यर्थः न अन्यस्मिन् कर्मज्ञानदेवतान्तरे भावः यस्य सः तत् समीचीनं मूले पुनः सर्वैः दध्यौ इत्येव लिखितं ददौ इति नास्ति कुत्रापि दध्यौ एतत् अङ्गीकृतम् अस्माभिः शुकदेवाचार्यः किं लिखितवान् सोऽपि व्यवच्छिद्य इति लिखितवान् व्यवच्छिद्य विनिश्चित्य इत्येव वर्तते वल्लभाचार्यैः किं लिखितं वल्लभाचार्यैरपि तथैव लिखितं वर्तते प्रायोपवेशं कर्तुं युक्त्या निश्चित्य युक्त्या निश्चित्य इति लिखितम् आचार्यैः एषः भावः एव स्पष्टः परन्तु व्यवच्छिद्य इत्यस्य व्यवच्छेदः इत्यस्य वस्तुतः शब्दकल्पद्रुमवचस्पात्यमपि अर्थः पृथक्त्वा एव छेदन इति लिखितं श्रीमद् गोस्वामी श्री पुरुषोत्तमचरण ज्ञातं वा आमां पुरुषोत्तमचरणदासः सोऽपि लिखितवान्
व्यवच्छिद्य। हम्म, हाँ, हाँ, अस्तु। व्यवच्छिद्य इत्येव वर्तते तत्रापि इत्थं व्यवच्छिद्य इत्यत्र हम्म। हम्म, हम्म, नैव लिखितं तत्र किमपि अर्थः नैव लिखितः अनेन अस्य श्लोकस्य हम्म। हम्म, अस्तु, हम्म, चिन्तयामि यत् हम्म, इदानीम् अवगतम्। प्रायो अर्थः अनीताः। सर्वत्रापि विनिश्चित्य सङ्कल्प्य इत्येव हम्म। अर्थः आमामां भावार्थः एव सः एव अस्य हम्म, शब्दस्य एवं। भवति। अस्तु दशव्या अस्तु। नैव दशव्याख्यानि अपि दृष्टानि हा? तत्र उत्तरीयपाठः दक्षिणीयपाठः इति वर्तते हम्म। पुनः व्यवस्थाया इति अतः एव स्वीकृतं यतः अस्तु। इदानीं व्यवस्थाया इति यदि लिख्यते तर्हि वि अवदात् उपसर्गः छाया इति भवति स्था धातुः स्था हम्म। धातोः अर्थः कः ष्टा गतिनिवृत्तौ इति वर्तते हा, हा, गति इत्यपि अर्थः भवति ष्टा स्था धातुः गतिनिवृत्तौ इति अर्थः वर्तते गतिः नाम ज्ञानं हम्म। ज्ञानस्य निवृत्तौ इत्यर्थः न ज्ञान ष्ठा गति अतः अवस्थाया इत्यस्य निश्चित्य इत्यर्थः लिखितः हम्म। ष्ठा गतिनिवृत्तौ इति वर्तते गतिनिवृत्तिः नाम ज्ञानं कीदृशं ज्ञानं संशयात्मकं ज्ञानम् इति स्वीकृत्य गतिनिवृत्तौ संशयज्ञानं दूरीकृत्य अर्थात् निश्चित्य विनिश्चित्य इत्यर्थम् उपवर्णयितुं शक्यते गतिः नाम गमनं तत्र हम्म। अवस्था इत्यस्य अर्थः पूर्णरूपेण अर्थः कः अवस्था इत्यस्य एकस्मिन् प्रदेशे स्थित्वा इत्यर्थः आम्। तत्र हम्म, अवस्थानं। तत्रोपजग्मुः भुवनं पुनाना महानुभावा मुनयः सदित्याः प्रायेण तीर्थादिगमपदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिः वसिष्ठः च्यवनः शरद्वान् अरिष्टनेमिः भृगुः आङ्गिराश्च पराशरः गादिसुतः अथ रामः उचत्यः इन्द्र इन्द्रप्रमतिः इद्मवाहः अनन्तरं मेधातिथिः देवलः आर्ष्टिशेनः भरद्वाजः गौतमः पिप्पलादः मैत्रेयः और्वः कवशः कुम्भयोनिः द्वैपायनः भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षि वर्याः राजर्षिवर्याः अरुणादयश्च नानार्षेय प्रवरान्यसमेतान् अभ्यर्च्य राजा शिरसा ववन्दे इति उक्तम् एते ऋषयः तत्र समागताः इति अत्र लिखितं वर्तते अन्ये च प्रसिद्धनामानः वर्तन्ते अत्र गादिसुतः विश्वामित्रः रामः परशुरामः इद्मवाहः इन्द्रप्रमति इद्मवाहौ इन्द्रप्रमतिश्च इद्मवाहश्च इन्द्रप्रमति इद्मवाहौ इत्यर्थः नारदादयः देवर्षयः रामादयः ब्रह्मर्षयः विश्वामित्रादयः राजर्षयः आमेलिंद जातिभेदकथनार्थं पुनः तत्र पुनर्वचनम् अरुणः आदिः येषान्ते तथोक्ताः ऋषीणां समूहः आर्षेयं तस्मिन् प्रवराः नानार्षेयप्रवराः तान् अभ्यर्च्य
अर्घ्यपाद्यादिकं तेषां कृते दत्त्वा शिरसा वन्दनं नमस्कारञ्च विधाय अयं परीक्षिते कृतप्रणामः सः कृतप्रणामः सन् तत्र इदानीं प्रायोपवेशं स्वीकृतवान् इत्यर्थः। ववन्दे राजा शिरसा ववन्दे इति वर्तते। तान् सर्वान् अपि अयं राजा परीक्षिते ववन्दे ववन्दाते ववन्दिरे वन्दनं चकार इत्यर्थः। ज्ञातं वा? एते बहवः ऋषीणाम् अत्र नामानि अत्र उल्लिखितानि सन्ति। अत्रिः, वसिष्ठः, चवनः, शरद्वान्, अरिष्टनेमिः, भृगुः, अंगिराः, पराशरः, गादिसुतः एते सर्वे। समीचीनं वा? आम्। रामः परशुरामः, कुम्भयोनिः अगस्त्यः, अनन्तरं नारदादयः देवर्षयः, रामादयः ब्रह्मर्षयः, विश्वामित्रादयः राजर्षयः, पुनः अरुणादयश्च काण्डर्षित्वविशेषेण पृथक् निर्दिष्टाः। नानार्षेयाणि ऋषीणां गोत्राणि तेषु प्रवरान् श्रेष्ठान् नानागोत्रेषु ज्येष्ठाः श्रेष्ठाः ये आसन् तेषां नामानि अत्र उल्लिखितानि नाना ऋषिसम्बन्धिप्रवरयुतानि इति वा। अनन्तरं किम् अभूत् इति उत्तरत्र उच्यते। हरये नमः। श्रीकृष्ण।